नमस्कारः मित्राणि, अहमस्मि प्रसन्नलक्ष्मी। भवतां सर्वेषां मम यूट्यूब् चैनल् प्रति स्वागतम्। लोके बहवः जनाः निवसन्ति खलु, तेषु श्रेष्ठः कः इति अनया कथया ज्ञास्यामः। विनायकः षण्मुखः च पार्वतीपरमेश्वरयोः पुत्रौ। एकदा नारदमहर्षि कैलासं गतवान्। सः एकं दिव्यं फलं परमशिवाय दत्तवान्। फलम् एकमेव, मम तु पुत्रद्वयं, कस्मै ददामि इति परमेश्वरः चिन्तितवान्। सः एकां परीक्षां करोमि इति निश्चितवान्। पुत्रद्वयम् आहूय, यः लोकस्य प्रदक्षिणं कृत्वा प्रथमम् अत्र आगच्छन्ति, तस्मै एव एतत् फलं ददामि इति उक्तवान्। तस्मिन् क्षणे षण्मुखः स्वमयूरवाहनम् आरुह्य लोकस्य प्रदक्षिणार्थं शीघ्रं गतवान्। विनायकः तथा कर्तुं न शक्नोति, यतः तस्य शरीरं स्थूलं, तस्य वाहनं मूषकः मन्दं गच्छति च। क्षणं चिन्तयित्वा सः जनकं पृष्टवान्, हे जनक, लोके श्रेष्ठतरः कः इति। वत्स, माता पिता गुरुः देवः चत्वारः लोके श्रेष्ठतराः इति परमशिवः उक्तवान्। तदा विनायकः विचिन्त्य स्वकर्तव्यं ज्ञातवान्। सः स्वमातृपित्रोः पार्वतीपरमेश्वरयोः एव प्रदक्षिणं कृतवान्। सन्तुष्टः शिवः विनायकाय फलं दत्तवान्। अत्रान्तरे लोकस्य प्रदक्षिणं कृत्वा तत्र आगतः षण्मुखः प्रचलितं सर्वं ज्ञात्वा विनायकस्य विजयम् अङ्गीकृतवान्। अतः उच्यते, भूप्रदक्षिणशक्येन सोमयागशतेन च यत्फलं जायते तश्च मातृपित्रोश्च सेवया। अर्थात् भूमेः षट्वारं प्रदक्षिणं करोति चेत्, शतसौम्ययागान् करोति चेत् तेन पुण्यं लभ्यते। तत्समानं पुण्यं मातृपितृसेवया लभ्यते। धन्यवादाः।